परब्रह्मणे नमः वसुदेवसुतं देवं कंसचारुणमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं श्रीमद्भगवद्गीता यदा प्रथमोऽध्यायः अर्जुनो शान्तयुगः धृतराष्ट्रोवाच क्षेत्रे कुरुक्षेत्रे समवेतायुषवः मामकाः पाण्डवश्चैव प्रेमकुर्वते सञ्जयवाच विश्वातु पाण्डवानीकं दुर्योधनास्तरा आचार्यमपसम्ममे राजा कृष्णमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यमहोदय चलो नृपतिपुत्रेण तव शिष्येन धीमताम् अत्र शूरमणेश्वरः भीमार्जुनसमायुधि युधानो विराजच्च द्रुपदश्च महारथः दुष्टकेतुस्तकितमः काशीदारस्य वीरवन् कुरुदिक्कुन्तिपूरस्य शैवस्य नरपुङ्गवः यदा मानुष्टा विक्रान्ता उत्तमोदस्य वीरवन् शावद्रुद्रुपदैत्यस्य सर्वैव महारथः कण्ठविशिष्टाय तान् बोध विशोतम नायकामम साम्यस्य सम्राटन्त चानुर्यमिते भवान् भीष्मश्च कर्णश्च द्रुपदश्च सन्तिञ्जयः अश्वत्थामाविकर्णश्च सामदत्तिस्तथैव च अन्येषा भगवाशूर भगत्यत्यत्यतरिवितं नानाशस्त्रप्रहानन्द शब्देव